अहम् चतुर्वादने उत्तिष्ठामि। अहम् चतुर्वादने उत्तिष्ठामि। अहम् पादोन सप्तवादने उत्तिष्ठामि। सप्तवादने दन्तदावनं करोमि। सार्ध सप्तवादने स्नानं करोमि। अष्टवादने प्रार्थयामि। अहम् नववादने भोजनं करोमि। भवान् कदा भोजनं करोति? भवान् कदा भोजनं करोति? अहम् पञ्चवादने क्रीडामि। भवान् कदा क्रीडति? कदा क्रीडति? स्वतंत्रदिवसः कदा भवति? स्वतंत्रदिवसः अगस्ट मासे भवति। गणतंत्रदिवसः कदा भवति? जनवरी मासे भवति। पृच्छन्तु, भवान् कदा उत्तिष्ठति? अहं सप्तवादने उत्तिष्ठामि। भवान् कदा पठति? अहं सायंकाले पठामि। भवान् कदा क्रीडति? अहं पञ्चवादने क्रीडामि।